्युदे जनयन्त प्रशस्तम् दूरे दृशम् गृहपादिमथर्युम् समग्निमस्ते वसवान्स प्रतिचक्षमवासे कुतश्चित् दक्षायोदमास नित्याः प्रेद्धो अग्ने दीदिः पुरो नोजस्रजा सूर्यायविष्ठ त्वाम् सस्वन्तमुपायन्ति वाजाः प्रदे अग्नयोग्नेभ्यो वरम् निःसुवीरासस्वोसुतन्तद्युमन्ताः यत्र नरः समासते सुजाताः दानो अग्नेयादयम् सुवीरम् स्वपत्यम् साहस्य प्रशस्तम् नयम् जापातरति जातु मावाय उपजमेति युवतिः सुदक्षम् दोषावस्तोर्हविष्माति घृताजी उपस्वेन मरमधिर्वसूयुः ईश्वा अग्ने पदहाराजीर्यभिस्तपोभिरदहोदरूथम् प्रणिश्वरम् चादगस्वामी वाम् आयस्ते अग्नयिधते अनीकम् वसिष्ठशुक्रदेति वह्पावाक उतो न येभिस्तपथैरिहस्याः वियेते अग्नेभेजिरे अनीकम् मर्तानः पित्र्या सः पुरुत्रा उतो न येभिः सुमना इहस्याः इमे नरो वृत्रहत्येषु शूरा विश्वादे वीरभिसन्तुमायाः ये मेधियम् वनयन्त प्रशस्ताम् मासूने अग्ने निषदामनृणाम् मासेषसो वीरता परित्वा प्रजापतिषु दुर्या सुदुर्या यमश्वी नित्यमुपजाति यज्ञम् प्रजावन्तम् स्वपत्यम् क्षयम् नः सृजन्मनाशेषसा वा प्रधानम् पाहिनो अग्ने रक्षसो अजुष्टात् पाहि धूर्तेररुषो अघायोः त्वायुजावृतनायोङ्भिष्याम् सेदग्निरग्नीङ्त्यस्त्वन्यान्यत्र बाजीतनयो वेणुपाणिः सहस्रबाधा अक्षरा समेति सेदग्निर्योपनिषदो निपाति समेद्धारमङ्गलमनुष्यात् सुजाता सः परिचरन्ति वीराः अयम् सो अग्निराहूतः पुरुत्रायमीशानः समिदिन्धे हविष्मान् पर्यवेत्रध्वरेषु होता त्वे अग्न आहवनानि भूरीशाना स आजूहुयामनित्या उभा शृण्वन्तो वहतु नियेधे निमो अग्ने वीततमानि हव्याजस्रो वक्षि देवतादिमच्छ प्रतीनयीम् सुरभिनिव्यन्तु मानो अग्ने वीरते परादा दुर्वाससे मातये मानो अस्यै मानाः क्षुधे मा रक्षसा ऋता भो मानो दमे मावनाजुहूर्थाः नो मे ब्रह्माण्यग्नमुच्छदाधित्वम् देवमघवद्भ्यस्तुषूदः रातौ स्यामोभया सादे यूयम् पात स्वस्तिभिः सदा नः त्वमग्ने सुगभो रङ्गसन् रत्सुधीतीनो सहसोदिः मा त्वे सजातन ये नित्या धर्मा वीरो अस्मन्नर्यो विदासीत् मानो अग्ने दुर्भृतये स चेषु देवेद्धेष्वग्निषु प्रवोचः माते अस्मान् दुर्मतयो भ्रमाच्चिद्देवस्य सूनो सहसो न सन्त समर्थो अग्ने स्वनीकदेव नमर्त्योयाजुहोति हव्यम् स देवता वसुमलिम् दधा धियम् सूरिरर्थी पृच्छमानयेति महो नो अग्ने सुभिजस्य विद्वान् रयम् सूरिभ्यावः मिलन्तम् येन विदम् सहसा पन्मदेवा वीक्षिता सायुषा सुवीराः नो मे ब्रह्माण्यग्नमुच्चसाधित्वम् देवमघवद्भ्यः सुषूदः
रामौस्यामोभया साते यूयम् पात स्वस्तिभिस्तदानः भद्रम् नो अभिवादयमानाः हरिः ओजस्वग्रे अद्यशोचा बृहत्य जतम् धूमगृह्णन् उपस्पृत दिव्यम् दानस्तु वैः संरस्मिभिस्ततनः सूर्यस्य राजम् दस्य महिमानामे रामुपस्तो रामयजनस्य यज्ञैः ये शुक्रदेवस्तु च योधियम् धास्वदम् देवाभयानि हव्या येन्यम् वो असूरम् सुदक्ष मन्दर्दूतम् रोदसी सत्यवाचम् मनुष्वदग्निम् मनो नाशमिद्धान्तमध्वराजतमिन्मा हेम सपर्यवो भरमाना अभिज्ञप्रवृञ्जते रमसाभिरग्नौ आजिह्वानाघृतपृष्टम् बृहद्वदध्वर्यवो हविडामर्जयध्वम् स्वाध्यो ओ विदुरो देवयन्तोऽसिश्रयोरथयुर्देवता पूर्वेषु जन्मातरादिघाने समग्रभो न समानेष्वञ्जन् उदयोराणे दिव्ये महीना उरादानक्ता सुदुघे धेनुः निर्गिषदा पुरभूते मघोनीनायज्ञयेजुविदायश्रयताम् विप्रायज्ञेषु मानोषेषु कारू मन्ये माम् जातवेदसायध्यै ऊर्ध्वन्नो अध्वरम् कृतम् भवेषुता देवेषु वनथो भार्याणि आभारदीभारदीभिः सजोषाजिला देवैर्मानुष्येभिरग्निः सरस्वती सारस्वतेभिरर्वाग्निस्रो देवीर्बलिभिरेदम् सदन्तु तन्नस्तुरीपमथ पूर्णयिष्णु देवत्वर्विराणस्य स्म कर्मण्यस्व दक्षो युक्तग्रावाजायते देवतामःपादेवानग्निर्हविस्सपिता सूदयाति सेदुहोता सत्यता रोजजाति यथा देवानाम् दहिमानिवेद आयाश्यग्ने समिधानो अर्वाजिन्द्रेण देवैः सरथम् सुरेभिः ्यन्नास्तामदीति सुपुत्रा स्वाहा देवा अमृता मादयन्ताम् अग्निम् वो देवमग्निभिः सजो राजयक्षम् दूतमध्वरे कृणुध्वम् यो मध्येषु निध्रुविर्मृता पातपुर्मूर्धा घृतान्नः पापकः क्रोधः सोदयपासे भिष्यम् यदा मनः संवरणाद्यस्थात् आदस्य पादो अनुवाति शोचिरथस्वते प्रजानम् कृष्णमस्ति उद्यस्य तेन पजातश्रेणोग्नेतरञ्जराजिहाराच्छाद्यामरुषोधूमये दिशम् धूतो अग्नीयसे हि देवान् यस्य ते पृथिव्याम् बाजो अस्रे तृषुयन्नातमनुतलम् भैः तेनेव दृष्टा प्रतिदृष्टये जयमनदस्वजुह्वावेक्षि तमनि दोषातमुषजीरमिष्टमग्निमत्यम् न मज्जयन्त नराः निशिता न अदिधिमस्य यो नौ दीताय शोचिलाहूदस्य वृष्णाः सन्दृक्ते स्वनीकप्रतीकाम्ययदृग्मोलरोच स उपाके दिवो न ते तन्यदुरे दिलुष्पश्चित्रो न सूरः प्रतिचक्षिभानम् यथा वस्वाहाग्नजेदासे महलीलाभिर्घृतबद्भिश्च हव्यैः तेभिर्नाग्ने अमीतैर्महोभिः सतनम् भूर्भिराजासीभिर्निपाहि या वा ते सन्ति दादृषे अधृष्टा गिरो वाजाभिर्नृपतीरुष्याः ताभिर्नस्तु नो सहसो निपाहे त्वत्सूरेञ्च रिन्द्रेञ्जातवेदः
निर्यद्भूते भस्वधि जिस्तु जिर्गार्त्वजा कृपालन्वा आरोचमाना आयो मात्रो रुसेन्यो जनिष्टदे भयज्याय सुक्रतुप्पावका येतानो अग्ने सौभागादि दीख्य विक्रतुम् सुचेत संवदेव विश्वासोदृभ्यो गृह्णते स सन्तु यूयम् पात स्वस्तिभिः सदा नः शुक्राय भानवे भरध्वम् भव्यम् मतिम् चाग्रजे सुभूतम् यो दैव्यायमानोराजनोऽष्यन्तर्विश्वायित्मराजिगाति सहृत्सा अग्निस्तरो नश्चिनश्चुयतो अजनिष्टमातुः संयो बला युवते सुचिदन् भूरि चिदन्नासमिदर्ति सद्यः अस्य देवस्य नमदज्जनी केयम् मन्ता स्वेतम् च गृभ्रे नियोगिभवम् पौरुषेयी मुवोच दुरोकमग्निराजवे सुशोच अयम् कविलकविषुप्रजे तामर्तेष्वग्निरवृतो निधायि समानो अत्र जुहुलस्सरस्वस्तदात्मे सुपनासस्याम आयोजोनिम् देवकृतम् सदा रक्षत्वाच्या अग्निरवृतादारीत् समोषाधीश्च बलिनश्च गर्भम् भूमिश्च विश्वधाय संविभर्ति ईशेष्या अग्निरमृतश्च भूरेरीशे राय सुवीर्यस्य धातोः मा त्वा भजन्तरतामन्दवीरामाप्सवः परिषदाममाधूवः परिषद्यम् चरणस्य लेग्नो नित्यस्य राजः पदायस्याम न शेषो अग्ने अन्यजातमस्य चेतानस्य वापसो विदुःखः न हीद्रभाजारानसुसेभोऽन्योधर्यो मनसामन्तबाहु अथाचितो गप्पुनरुत्सजेत्यानो वाज्यभीषाणे ध्रुव्याः त्वमग्ने मनुष्यतोरिपाहितमोनसरहरामन्नभजात् सन्त्वाध्वस्पन्वलभ्ये दुपाधस्तम् रजस्पृहयायः सहस्री एतानो अग्ने सौभागादिदीक्ष्य विक्रमम् सुचेत संवदेम विश्वास्तोतृभ्यो गृह्णते स सन्तु यूयम् पात स्वस्तिभिः सदा नः प्राग्नये वसे भरध्वम् गृहम् दिवो रतये पृथिव्याः एवम् विश्वेणामृतानामुपस्थे वैश्वानरो वा वृधे जाग्रबद्भिः दृष्टो द्विविधा यज्ञः पृथिव्याम् नेता सिन्धूनाम् मृगभस्त्यानाम् समानोषीरभिविशो विभाति वैश्वानरो वा वृधानो वरेण तद्भिया विष आयन्नसिक्नीरसमनाजहतीर्भोजानानि वैश्वानरपूर्वेशोजानः पूर्वजग्नेतरजन्नदीदे तवत्रिधातु पृथिवी बुधयोर्वैश्वानरप्रथमग्ने सचन्त त्वम् भासा रोदसी आतन्तालश्रेण सोऽषासोऽसूचानः त्वामद्देहनयो वामसानाविरस्रन्ते धुना यो घृताजीः पतिम् कृष्टीनाम् रक्ष्यम् रयीणाम् वैश्वानरमुनताम् केतुमह्नाम् त्वे असुर्याभोङ्गिरम्भङ्क्रतुम् हिते मित्रमहो दृशन्त त्वम् दस्योङ्क्रोकासो अग्न आज पुरुज्योतिर्जन जन्नार्याय स जायमानः परमेव्योमन्नायुर्नपाथः परिपासि सद्यः त्वम् भुवजा जनयन्नभिक्रन्नपत्याय जातवेदोदशन् तामग्ने अस्मे इडमेलाय स्वै स्वानरद्युमतीम् जातवेदः जाराधः पिण्डासि विश्ववारपृथुस्रवो दादृषे मर्त्याय
तन्नो अग्ने मघवद्भ्यः पुरुक्षणम् दयिन्निवाजाम् सुरुत्यम् युवस्व ऐश्वरमहीनः शर्मा यच्छ रुद्रेभिरग्ने वसुभिः सदोराः असुरस्य प्रशस्तिम् पुंसः कृष्टीनामनुमाद्यस्य इन्द्रस्येव प्रदपदस्कृतानि वन्दे दारुम् वन्दमानो विवग्मि कविम् केतुम् धासिम् भानुमद्रेर्हिण्वन्तिसम् राज्यम् रोदस्योः पुरन्दरस्य गीर्भिराविवासेऽग्नेर्वृतानि पूर्या महानि मृद्रवायः पणीन्द्रश्रद्धा प्रदान्दस्योऽङ्ग्रग्निर्वीवाय पूर्वश्च कारापराङ्गयजून् यो अपाचीनेतमसि मदन्ति प्राचीश्च कारणतमस्सचीभिः समीशानम् वस्तो अग्निङ्ग्रीणीषेणानदम् दमयन्तम् मृतन्योन् यो देह्यो अनामयद्वधस्नैर्यो अल्यपत्नीरुषधस्तकार स निरुध्यानगोषो यक्को अग्निर्विषश्चक्रे बलिगृधस्तहोभिः यश्च सर्वन्नुपविश्वे जना स एवैतस्तुस्तु मतिम् वीक्षमाणाः वैश्वानरो बलमारोदस्यो राग्निः सदातपित्रोरुपस्थम् आदेवो ददे बुद्ध्या आपसूनि वैश्वानर उदीता सूर्यस्य आदमुद्रालवलादापरस्पादाग्निर्दादे दिव आपृथिव्याः प्रभो देवम् च सहसानमग्निमस्वन्नभाजिनम् हिषे नमोभि भवानो दूतो अध्वरस्य विद्वान् प्रा देवेषु विविदे विगद्रुह आयायज्ञे मध्या अनुस्वामन्द्रो देवानाम् सख्यम् जोषाणः आदानसुषुषैर्नदयन् पृथिव्याजम्भेभिर्विश्वमुषधग्मनानि प्राचीनो यज्ञस्तुधिगम्यपर्यक्रीणीते अग्निलीलितो न होता आमातरा विश्ववारेहुपानो यजो यविष्ठयज्ञे सुसेवाः सद्यो अध्वरेण चिरम् जानन्दमानुषासो विचेदसो येषाम् विषामधायि विश्वदर्दुरो मे एग्निर्मन्द्रो मधुपचारता वा असादिप्रदो वह्नैराजगण्डानग्निर्ब्रह्मा निषदाने विधर्ता यौश्चयम् पृथिवी वा मृधाते आयम् गोधादिजाति विश्ववारम् एते द्युम्नेभिर्विश्वमातिरन्धमन्त्रम् ये वा सन्दर्यादक्षन् प्रये विशस्तिरन्धश्रोणमाना आये मे अस्य दीधयन्धृतस्य नो त्वामग्नजीमहे वसिष्ठायि सारम् सूनो सहसो वसूनाम् युषम् स्तोतृभ्यो मघवद्भ्यूयम् पादस्वस्तिभिः सदा नः इन्द्रेराजातमनजो नमोऽभिर्यस्य प्रतीकमाहूतम् घृतेन नरो हव्येभिरीलते सवासाग्निरग्रमुषसा मशोचि अयमुष्यसुमाभाम् कवे दिवोता मन्त्रो मनोषो यः को अग्निः विभागस्य सृजानपृथिव्याम् कृष्णपाभिरोषाधीभिर्ववक्षे अजानो अग्ने विवासस्तु भृत्यम् कामस्वधामृणवस्यमानः कदा भावे भवदायस्तु तत्र राजो मन्दारो दुष्टरस्य साधोः प्रायमग्निर्भारतस्य दृण्डे वियत्सूर्यो नोचते बृहद्भाः अभियम् पूरम् मृदानाथ तत्सौ द्यूतानो दैव्यो अदितिः सुश्रोच
असन्यत्ते आहवनानि भूरि भुवो विश्वे विश्वमनानीकैः सुदस्येदग्ने गृङ्गिणे गृणानस्वयं वरधस्वलनन्वम् सुजात इलम् वदस्तदसा संसहस्रमुदग्नये निरीष्टद्युमर्हाः संयस्तोतृभ्य आपये भवादिद्युमदवीवचादनम् रक्षोः नो त्वामग्नयेमहे वसिष्ठायीशानम् सूनो सहसोपसूनाम् इषम् स्तोतृभ्यो मघवद्भ्यारड्यूयम् पादस्वस्तिभिस्तदानः अबोधिजालपुषदामुपस्ताद्धोता मन्द्रः कविता मत्पावकः तथादिकेतुमुभयस्य चन्दोराव्या देवेषु द्रवीणम् सुहृत्सु स शुक्रतुर्यो विदुरः पलीनाम् पूरानो अर्कम् पूर्वभोजसम् नः होदा मन्त्रो विश्रान्तमूना स्थिरस्तमो दर्शे राम्याणाम् अमोरः कविरजीतिर्विवस्वांसु संसम् मित्रो अदितिशिवो नः चित्रभानुरुषदाम् भात्यग्रेपाम् गर्भः प्रस्वाविवेश ईरेण्यो भोमनुषो युगेषु समनगासु सज्जातवेदाः सुसंवृता भानुनायो विभाजे प्रजिगावः समिधानम् भूधन्त अग्नेयादिदूत्यामायीषण्यो देवान् गच्छा ब्रह्मकृता गणेन सरस्वती मनुरो अश्विनापो यक्षी देवान्नर्थेयाय विश्वान् त्वामग्ने समिधानो वचक्षोजरोधम् हन्यक्षीलाये पुरन्धिम् ूरम् पादस्वस्तिभिस्तदानः उषो न जानः पृथुपाजो अश्रेद्धविद्युदीर्जच्छोऽसु जानः पृषारनिश्रुतिराभातिभासाधियो हिन्वानभूसतीरजीवः स्वा अन्नवस्तो ऋषदामरोचिगन्तम् बाणामुसुयोनमन्व अग्निर्जन्मानि देवापि विद्वान्द्रवद्धूतो देवया पापनिष्ठः अच्छागिरो मदयो देवयन्तीरग्नियन्ति द्रवीरम् भिक्षमाणाः सुसन्दृशम् सुप्रतीकाम् स्वन्तम् गव्यवः मरतिम् मानुषाणाम् इन्द्रम् नो अग्ने वसुभिः सजोषा रुद्रम् रुद्रेभिरावः बृहन्तम् आदित्येभिरजेजम् विश्वरञ्जाम् बृहस्पतिभिर्वाभिर्विश्ववारम् मन्द्रम् होदानभुषिजोरिभिष्टमग्निम् विषयीलते अध्वरेषु स यैषवाकभद्रलीनामतन्द्रो दूतो यथाय देवान् अस्य ध्वरस्य प्रकेतो न हृदे त्वदमृता मादयन्ते आविश्वेभिः सरसम् याहि देवैर्न्यग्ने होता प्रथमः स देह त्वामीरते अजुरम् दूत्याय हविष्मम् दस्तदमिन्मानुषासः यस्य देवैरासदो बर्हिरग्नेः अन्यस्मै सुदिनाः भवन्ति त्रिस्थीदत्तो प्रतीकदुर्वसो नेत्वे अन्तर्दासुषे मर्त्याय मनुष्यदग्नयक्षिदेवान् भवानो धूतो अभिषस्ति पापा अग्निरीशे बृहतः ध्वरस्याग्निर्विश्वस्य हविषः कृतस्य कृतम् ह्यस्य वसवो जिषन्ताथा देवादधिदेहव्यवाहम् आग्नेवरविरज्याय देवालिन्द्रज्येष्ठास इह मादयन्ताम् इमम् यज्ञम् दिवि देवेषु धेहि यूयम् पादस्वस्तिभिस्तदानः अगन्नमानमादायविष्ठाञ्जो दीताय समिद्धस्वेदुरोणे चित्रभानम् रोदसी अन्तरुर्वी स्वाहृतम् विस्तदः प्रत्यन्तम् स
समन्ना विश्वाजुरितानि साह्वानग्निष्टा वेदमहाजातवेदाः सनो रक्षिणद्दुर्जालभज्जादस्मान्तनो मघोनाः त्वं वरुण उत मित्रो अग्ने त्वां वर्धन्ति मतिभिर्वसिष्ठाः देवसु सुषणनानि सन्तु यूयं पादस्वस्तिभिस्तदानः नाग्नये विश्वसुते धियं दे सुरग्ने मन्नासीतिं भारध्वम् प्रीणानो वैश्वानरा जयता ये मतीनाम् त्वमग्ने रोदिरासोऽसु च न आरोदसी अवृणायायमानः परम् देवाभिसत्तेरमुञ्चो वैश्वानरजातवेदो महित्वा जातो जलग्ने भुवनाव्यक्षः पशून्न गोपायिर्यः परिज्मा वैश्वानर ब्रह्मणे विन्दगाधुम् यूयम् पाद स्वस्तिभिः सदा नः समिधा जातवेदते देवाय देवभूतिभिः हविर्भिः शुक्रसोजिरे नमस्विनो वयम् दासे माग्नये वयम् ते अग्ने समिधाभिदेव वयम् दासे मसुष्टदीयजत्र वयम् हृदेनाध्वरस्रहो दर्वयम् देव हविषा भद्रसोचे आनो देवेभिर्व देवभूतिमग्ने जाहि वरकृतिम् जुषाणः तुभ्यम् देवा यदादस्याम यूयम् पाद स्वस्तिभिः सदा नः उपसस्याय वीरुड आस्ये जुहुदा हविः यो नो निदिष्टमाप्यम् यः पञ्चचर्षणीरवीरि सदा ददमे दमे कविर्गृहपतिर्युवाः स नो वेदो अमात्यमग्ने रक्षतु विश्वताः उदास्मान् पात्वम् गासः कमन्नस्तो मामग्नये दिवस्येनाय जीजनम् वस्वः कुविद्वनादीनः स्वार्गायस्य श्रियो धृते रजिर्वीरवतो यथा अग्ने यज्ञस्य शोचतः सेवाम् वेदुवरकृतिमग्निर्जोषत नो गिराः यजिष्ठो हव्यवाहरः निर्वाणक्षविस्पदेद्युमन्तम् देव धीमहि सुवीरमग्न आहुज क्षतपुस्रश्च दीनिस्वयम् सुवीरस्त्वमस्मयोः उपत्वा सादजेन नो विप्रासोऽयन्ति धीतिभिः उपाक्षदासहस्रुणी अग्निरक्षांसिदेधरि शुभ्रसो चिरवत्यः शुचिः पापकलीड्याः स नो राधांस्याभरेशानः सहसोजः भगश्च दातुवार्यम् त्वमग्ने वीरमद्यसो देवश्च स पिता भगाः दिदिश्च दाधिवार्यम् अग्ने रक्षा नो अम्घसः प्रतिष्पते परीषदः सपिष्ठैरजरोदः अथा मलीनायस्य नादृष्टो नृपीतये पूर्भवासदभूजिः तन्नः पाह्यम् रासो दोषावस्तरघायतः दिवानक्रमदाभ्य एनावो अग्निर्नमासोऽर्जो न पादमाहूवे प्रियम् चेदिष्ठमरयम् स्वध्वरम् विश्वस्य दूतमृतम् स योजते अर्षा विश्वभोजसा सदुद्रभस्वाहुतः स्वब्रह्मा यज्ञस्तु स भीमसूनाम् देवम् राधो जनानाम् उदस्य सोदिरस्थायुक्वारस्य वीरुषाः उद्धूमासो अर्षासो दिविस्मृतस्तमग्निमिन्धते नराः ूतम् गृह्महे यदस्तमम् देवाङ्गीतयेव विश्वासूनो सहसोमत्तभोजधारास्मदभ्यद्वेमहे त्वमग्ने गृहपातिस्त्वम् होतालो अध्वरे
तमुभूता विश्वमार प्रचेताय क्षिरेषी च वार्यम् कृतिरत्नम् यजमानाय सुक्रतो त्वम् यरत्नधासि आराजतेशीशी विश्वपृथ्वीरम् सुतम् सोऽयश्च दक्षते त्वे अग्ने स्वाहुत प्रियासः सन्तु सूरजः यन्त्रारोजे मघवा लोजनानामूर्वान्दयन्तगोणाम् एषामिलाहृदहस्तादुरोणाभिप्रादानिषीदति ध्रुवोच्छानः शर्म दीर्घश्रुत् स मन्त्रया च जिह्वजा वह्नीरासा विदुष्टरः अग्नेरयम् मघवद्भ्यो नावाहव्यदातिम् च सूदय एराधास्या मघाकामेन श्रवसो महः ृहिपत्रभिष्टम् सदनम् भूर्भिर्याविष्ट्या देवो भोद्रविनोदा पूर्णाम्बीवक्त्यासिजम् उद्वासिन्दध्वमुपावृणध्वमादिद्वो देवबोहते तम् होतारमध्वरस्य प्रचेतसम्बन्धिम् देवा गृण्वत तथातिरत्रम् विधते सुवीर्यमग्निर्जनाय दासुषे अग्ने भवसुषमिधासमिद्धमुत बर्हिरुर्भिरा विस्तृणीताम् उतद्वारमुषतीर्विश्रयन्तामुत देवाङ्कुशदावहेह अग्ने वीहिहविषाय क्षीदेवान् स्वधरागृहीयातवेदः स्वध्वराकारति जातवेदायक्षद्देवा अमृतान् विप्रयच्च वांसवेश्वार्याणि प्रेतसरत्या भवन्ताशिषो नो अद्य त्वामुचेदधिरेहव्यवाहम् देवासो अग्नभूर्जानम् दस्याम महो नो रत्नाविदधैयानः े हजरत्तरस्येन्द्रविश्वा वामाचरितारो असन्वन् त्वे गावस्तुघास्त्वे ह्यस्वास्त्वमसूदेव यते मनिष्ठः राजेवीक्षे सेवामद्युभिरभिदुष्कविसन् विशालिरोभिरस्वैस्वायुधीः राजे अस्मान् इमामृत्वापस्पृधानासो अत्र मन्द्रायिरोदे भजन्तीरुपस्थो अन्वाचीते वत्स्या राजजे दस्यामदे सुमताविन्द्रशर्मन् धेनम् नत्वा सूयवासे सुदुःखान्वब्रह्मादेव दृष्टः स्वामिन्ने गोपतिम् विश्व आहारेन्द्रस्तुमतिम् गन्त्वच्छ अन्नाम् त्रिजित्वप्रधाना सुदास इन्द्रो गाधान्यकृणोत्सु पारा शर्धन्तम् द्रव्यमुदधस्य नव्यश्रापम् सिन्धू नाम कृणोदसस्ति पुरोणायित्तुर्वसो यक्षुरासीद्राजे मत्स्यासो निशीता अपीव सृष्टिम् चक्रभृगवो दृश्यमसखायमतरद्विषोजो आवर्थासो फलानसो फलन्तालीनासो विषाणिनः शिवासाः आयोन यत्स धमा आज्ञस्य गव्यादृत्सभ्यो अजगन्युधानेन सुराध्यो अदितिम् श्रेवयम् गर्भे परुष्णीम् मह्नापृथिवीम् पत्यमानः परुष्कविलासयच्चायमानः ईजुरर्थान्यर्थम् वरुष्णीमासुश्चलेदाभिवित्त्वम् जगाम सुदासीन्दः सुदुगानमित्रानरन्धयन्मानुषे वध्रीवादः ईजुर्गावोलयव साधगोपायसा कृतमभिमित्रम् चिदासाः
कृष्णीनाम कृष्णीनि प्रेरितादसृष्टिम् चक्रम् नीवारन्दायश्च एकम् सतिम् दस्रवस्यामयी कर्णयोर्जान्राजान्यस्ताः तस्मो न सद्भन्निषीदादिबरिहिस्सूरसर्गमनुभवेन्द्रायेणाम् भोजे सद्यो विश्वाधृङ्गिरान्येणामिन्द्रः पुरस्तप्तदग्धः ृत्रेगजम् भाग्येष्णा पूर्वम् विदते वृद्धवाचम् सहस्रासो अधिरग्दु भोजु विश्वेरिन्द्रस्य वीर्या कृतानि इन्द्रेणैते दृत्स भो मे वीडानापो न दृष्टा धवन्तनीः दुर्विमित्रादर्विश्वानि भोजाना सुदासे अर्धम् वीरस्य सुतपामनिन्द्रम् परासर्धम् तम् नुनुते अभिक्षाम् इन्द्रो मन्युम् मन्युम्यो विमाय भेदे पथोपत्तनिम् पत्यमानः आद्रेण सिद्धद्वेकम् चकारसिंह्यम् चित्वे त्वेनाजघान अवस्रक्तिर्वेशाव्यश्चरिन्द्रः प्रागच्छद्विश्वा भोजना सुदासे स्वन्तो हि सत्र भोरारधुष्टे भेदस्य जिच्छर्धतो विन्दरन्ध्यम् मर्त्राङ्गेन स्तु भतो यः करोति दिग्मम् तस्मिन् निज हि वज्रामिन्द्र आवदिन्द्रम् यमुना कृत्सवस्त्रप्रात्र भेदम् सर्वदा तामुदायते अजहस्य सिद्ध भोजक्षवश्च बलिम् शीर्षाणि जभ्रुनश्चानि नतरयिन्द्रतुमतयोनराज सञ्चक्षे पूर्वा मृतसो ननूत्नाः देवकञ्चिन्वान्यमानम् च गन्धारपत्मना बृहदसंरम्भे त्रये गृहातमामधुस्वाजामरासतस्तनरा दुर्वदिष्ठः भोजस्य रक्षम् मृगन्ताधा सूरेभ्यः सुदिनाभ्युक्षाणप्तुर्देववादस्य देवोद्वारथा वधूमन्ता सुदासाः अर्हन्नग्ने वैजवनस्य दानम् होते वसद्मवर्ये विरेभन् चत्वारो मा पैजवनस्य दानास्मद्दिष्टयक्रिसमिनो निरेके विश्वासो मा प्रतिविष्टा सुदासस्तोकम् तोकाय श्रवसे वहन्ति यस्य श्रवो रोदसी अन्तरुन्वीशीर्ष्णे शीर्ष्णे विभवाजाः विभक्ता सप्तेदिन्द्रम् न श्रवतो गृणन्ति निजुध्यामधिमासितादभीते इमम् न रोमरुतः सदा निजुबोदासन्न पितरम् सुदासाः अविष्टनामैजवनस्य केतम् दूनासम् क्षत्रमलरम् तु भोजु यस्मशृङ्गाडो न भीमलेकः कृष्टीश्चावजाधिप्रविश्वाः यस्य स्वतो अदाशुशोकजस्य प्रयन्तासि सुष्वीतराजवेदाः त्वम् हत्यदिम् प्रबुत्समा वस्तुश्रोषमाणस्तन्वार्ये दासञ्जच्छुष्टम् कुजभञ्जस्मारम् धय अर्जुनेयाय शिक्षन् त्वम् धृष्णो दृषता वीतहम् यम् प्रापो विश्वाभिरुतिभिः सुदासम् पौरोगुत्सिम् प्रसदस्युमा भाक्षेत्रसादावृत्रहत्येषु पूर्वम् त्वम् नृभिर्नृमणो देववीतौ भूरीणि वृत्राहर्यस्वहंसि त्वन्निदस्यम् सुमूरिन्धुनिञ्चास्वापयोदभीतले सुमन्तु
तवच्चोत्नानि वज्रहस्तानि न भयत्पुरो न मतिम् च सद्यः निवेशाने सततमाविवेशीरहन्त वृत्रम् नमोऽसि बुदाहन् राता इन्द्रभोजनानि रातहम् जागराजुरे द्वारे ृष्णेहरीव्रागिवद्यन्तो ब्रह्माणि पुरुषागवाजम् माते अस्याम् सागतापन्मनिष्ठा भगाज भूमहरिव परावै राजस्वलोकेभिर्वरोचैस्तव प्रियासः सूर्यश्याम प्रियासयित्ते मघवन्नभिष्टो नरो मदे मदरणे सदायः करिष्यन् सत्यश्चिन्नुते मघवन्नभिष्टौ नरः संसंयुक्तसाभुक्तास्मान्ेष्वयुज्यायतस्मै एते स्तोमानृतमनुभ्यमस्मद्यम् चो ददातो मघानि ेषामिन्द्रे शिवो भूः सखा चूरो पिता च नृणाम् नूयिन्द्रगोरस्तवमानभूती ब्रह्मजूतस्तन्वामावृधस्व उप नो वाजान्निमेक्ष्युपस्तेऽन्यूयम् वादस्वस्तिभिस्तदा उभद्रम् नो अपि वादयमनाः ृदानमोन सो मनश्चित् हन्तारिन्द्रसुबाणप्रावेन्नु भीरोजरिदागमूती कर्ता सुदासे अहवाहुरोगम् दातापसुमुहुराधाजुषे भूत् युद्वानर्वाघ जगत्समद्वासुरस्रत्राघाज्जनुषेमराः व्यासैन्द्रप्रदाना स्वजाविश्वम् शत्रूयन्तम् जघान उभेजीलिन्दरोदीमयित्तावप्राथमीषीभिस्तुविष्मः निवज्रमिन्द्रो हरिवान्विक्षन् सबन्धसामदेषु बाहूवोच वृषाजजानवृषाणम् प्रायतमो चिन्नारीनर्यम् ससूव प्रयस्येनानीरधनभ्यस्तेन सत्त्वारवेण नो चित्सभ्येषदेजनो नरे नन्मनोजो अस्य घोरमाविवासात् यज्ञैर्यैन्द्रेदधेर्वाम् शिक्षयस्य राजऋतमारुतेजाः यदिन्द्रपूर्वो अपराजरिक्षन्नयज्ञान्कनीयसो तेष्णम् अमृतगिरिपर्यासीतदूरमाचित्रचित्यम् भरारयिन्नाः यस्तायन्द्रप्रियोजनो ददा सुरसन्निवेके अद्रिपस्सखादे वयम् ते अस्याम् सुमतौ च निष्ठास्यामवरूथे अग्नदौर्वीतौ येन स्तोमो अधिक्रतृषादपुतस्तामुर्माघवन्नक्रपिष्ट राजस्कामोरिदानन्त आगन्त्वमङ्गसक्रमस्व आसकोलः सदायन्द्रत्वजदाजायुषे धात्मनाथये मघवानो जिगन्ति अस्येषिते अस्तु सर्यूयम् पादस्वस्तिभिः सदा